ह्रीं क्लीं ऐं मरं बं बं हं सं तं पं पं बं मं मं हं हं सं सं तं तं पं पं छं छं श्रीं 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 त्रां त्रां त्रीं क्लीं द्रवे द्रवे नमो रते भगवते श्रीमते। ॐ ह्रीं क्रों मम पापं खण्डे खण्डे जय जय दह दह पच पच पचे पचे। ॐ नमो अरं छं श्रीं श्रीं हं सं छं बं रहया सह शां क्षीं क्षुं क्षीं क्षं क्षुं क्षौं शं शः श्रीं ह्रां ह्रीं ह्रूं ह्रं ह्रं ह्रूं ह्रौं ह्रं ह्रः ह्रां ह्रीं द्रवे द्रवे नमो रते भगवते श्रीमते। ठ ठ अस्माकं श्रीरस्तु, वृद्धिरस्तु, तुष्टिरस्तु, पुष्टिरस्तु, शान्तिरस्तु, कान्तिरस्तु, कल्याणमस्तु, स्वाहा। एवम् अस्माकं कार्यसिद्ध्यर्थं सर्वविघ्ननिवारणार्थं श्रीमद्भगवदर्हत् सर्वज्ञ परमेष्टि परम पवित्राय नमो नमः। अस्माकं श्री शान्ति भट्टारक पाद पद्म प्रसाद सद्धर्म शुक्लैरारोग्यैश्वर्य अभिवृद्धिरस्तु। सद्धर्म सशिष्य परशिष्य वर्गापस्तन्तु नः। ओम विश्वने श्री वर्धमान पर्यंत चतुर्विंशति श्रेष्ठ श्रीमान हर्ष जैन जी, उनकी जगह के नाम क्या है, कहाँ से वासिना सपरिवार एवं श्रेष्ठी श्रीमान अभिषेक जैन जी, ववे निवासिना सपरिवार एवं श्रेष्ठी श्रीमान रविकांत जैन जी, बंडा निवासिना सपरिवार एवं श्रेष्ठी श्रीमान संदीप जी, टीकमगढ़ निवासिना सपरिवार एवं मंजू जी, रिंकी जी, सविता जी, सुनीता जी, ममता जी एवं अभय तानम संयुक्त परिवार से एवं गौरव एवं श्रेष्ठ श्रीमान गौरव जी, रजनी जी, मेरू जी, सुनपरा निवासिना सपरिवार एवं श्रेष्ठ श्रीमान अशोक कुमार जैन जी, एडवोकेट श्रीमती मीना जी, आगरा निवासिना सपरिवार एवं श्रेष्ठ श्रीमान प्रफुल्ल कुमार जैन जी, उषा जी, राजन जी, इंदौर निवासिना सपरिवार एवं उड़ीसर मंदिर के जीर्णोद्धार के सफलता पूर्वक जीर्णोद्धार हेतु एवं हर्ष जैन जी की बहन की शादी के, हर्षिता जैन जी के शादी के सफलता हेतु शुभ शुभ मंगल क्या अवसर पर सब अच्छे से हो, इसके लिए कुल की समस्त छात्र छात्राएं व्याधिं घिनन्तु, व्याधिं घिनन्तु, व्याधिं घिनन्तु। श्रीजिनाभिषेक पूजन प्रसादात् अस्माकं सेवकानां सर्वदोष रोग पीडा विनाशनं भवतु। मम कामं, प्रतिकामं, बलिकामं, क्रोधं, पापं वैरं च सर्वजीवानन्दनं, सर्वजनानन्दनं, सर्वभव्यानन्दनं, सर्वगोकुलानन्दनं च सर्वराजानन्दनं, सर्वग्रामनगर कीर्तन पट्टं पट्टनं सम्भानन्दनं सर्वानन्दनं कुरु कुरु स्वाहा। यत् सुखं त्रिषु लोकेषु व्याधिव्यसनवर्जितम् अभयं क्षेमम् आरोग्यं स्वस्तिरस्तु विधीयते। शान्तिरस्तु, शुभमस्तु, स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं परमस्य अवसानार्थध्यानमर्यन्ताणं ह्रौं सं शान्तिं कुरु कुरु स्वाहा। ॐ ह्रीं श्रीं क्लीं ऐं परमस्य अवसानार्थध्यानमर्यन्ताणं ह्रौं सं शान्तिं कुरु कुरु स्वाहा। आयुर्वल्लिविलासं सकसुकृत्वात्मनल्पं धीरं वीरं शरीरं निरूपं च कीर्तिं सिद्धिं वृद्धिं समृद्धिं विदुतदानि स्वदुच्चै प्रतापं कान्तिं शान्तिं समाधिं विदुर्जगन्मध्यमा। शान्तिधारा, शान्तिधारा, शान्तिधारा। सम्पूजिकानां प्रतिपालकानां यतीन्द्रसामान्यतपोधराणां देशस्य राष्ट्रस्य पुरस्य राज्ञा करोतु शान्ति भगवान् जिनेन्द्र, करोतु शान्तिं भगवान् जिनेन्द्र, करोतु शान्तिं भगवान् जिनेन्द्र।